तत्थिरूपं तवैव मूर्तित्रयेश्वर सदाशिवपञ्जगं यत् प्राहु परम्मा वपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपते त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुर् धातातु सत्त्वविरलो रजसेवपूर्ण सत्त्वोत्कटत्वमपि चास्ति तमोविकार चेष्टादिकञ्च तव शङ्करनाम्निमूर्तौ तं च त्रिमूर्त्यधिकदं परपूरुषं त्वां शर्वात्मनापि खलु सर्वमयत् ेतो शंसद्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यपि दृढं बहु न प्रमाणं श्रीशङ्करोऽपि भगवान् सगणेषु तावत् त्वामेव मानयति यो न हि पक्षपादि त्वन्निष्ठमेव स हि नामसहस्रकादि व्याख्याभवस्तुतिपरश्च गतिं गतो दे मूर्तित्रयाधिकमुवाच च मन्द्रशास्त्र स्यादौ कलाय सुषमं सकलेश्वरं त्वां ध्यानञ्जनिष्कळमसौ प्रणवे खलु त्वामेव तत्र सकलं निजगादनान्यम् समस्प्रसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमेव वर्ण्यते त्रिमूर्तियुक्सक्त्यपदत्रिभागत परं पदं ते कथितं न शूलिन इह तस्यैव नाम हरिषर्वमुखं जगाद श्रीमाधव शिवपरोऽपि पुराणसारि ये स्वप्रकृत्यनुगुणागिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारि स्कान्दादिकेषु तव हानि भूतार्थकीर्त्यरनुवादविरुद्धवाद त्रेधार्थवादगदय खलु रोचनार्था स्कान्दादिकेषु भोत्रविरुद्धवादामसत्त्वपरिभूत्युपशिक्षणाद्या यत्किञ्चिदप्य विदुषापि विभोमयोक्तम् तन्मन्द्रशास्त्रवचनाद्यभि दृष्टमेव व्यासोक्तिसारमय भागवतोपगीता क्लेशान् विधूय गुरु भक्तिपरम्परात्मन् सर्वत्र गोविन्द नाम